दशकम् 61 विप्रत्यनुग्रहम् ततश्च वृन्दावनदोदिदूरदो वनं गतस्त्वं खलु गोपगोकुलैः हृदन्तरे भक्ततरद्विजाङ्गना कदम्बकानुग्रहणाग्रहं वहन् ततो निरीच्या शरणे वनान्तरे किशोरलोकम् क्षुदितं तृषाकुलम् अदूरदो यज्ञपरान् द्विजान् प्रति विसर्जयोदी दिव्या जनायता गदेष्वदोते स्वभिदायते बिदा कुमारकेशो धनयाजिषु प्रभो श्रुतिस्थिरा अप्यभिनिन्युरश्रुतिं न किञ्चिदूचुश्च महीसुरोत्तमाः अनादराल् किन्न धियो हि बालकाः समाययुर्युक्तमिदं हि यज्वसु चिरादभक्ता खलु ते महीसुरा कथं हि भक्तं त्वयि दै समर्प्यते निवेदयध्वं गृहिणी जनाय मां दिशेयुरन्नं करुणाकुलायिमाः इति स्मृतार्थं भवतेरिता गदाः ते दारगादारजनं ययाचिरे गृहीतनाम्नि त्वयि सम्भ्रमाकुलाः चतुर्विधं भोज्यरसं प्रगृह्यताः चिरं धृतत्वल् प्रविलोकनाग्रहाः स्वगैर्निरुद्धा अपि तु रमाययुः विलोल पिञ्जं शिकुरे कपोलयोः समुल्लसत् कुण्डलमार्द्रमीचिदे निदाय बाहुं सुहृदं ससीमनि स्थितं भवन्तं समलोकयन्तदाः तदा जकाजिल् तदुभागमोद्यतो गृहीतहस्ता दयितेन यज्वना तदैव सञ्जिन्त्य भवन्तमञ्जसा विवेश कैवल्य अहो कृतिन्यसौ आदाय भोज्या अनुगृह्यता पुनः स्वदङ्गसङ्ग स्पृगयो जदीदृहम् विलोक्य यज्ञाय विसर्जयन्निमाः सकर्तभर्तॄन् अपिता स्वगर्भणान् निरूप्य दोषं निजम् अङ्गनाजने विलोक्य भक्तिं च पुनर्विचारिभिः प्रबुद्धतत्त्वै स्वमभीष्टुदो द्विजै मरुल्पुराधीश विरुन्धिमे गदान् सर्वत्र गोविन्दनाम सङ्कीर्तनम् दशकम् 62 गोवर्धनयागम् कदाचित् गोपालान् विगिधमग संभार विभवान् निरीक्ष्य त्वं शौरे मघवमदम् ऊर्ध्वं सितुमनाः विजानन्नप्येदान् विनय मृदु नन्दादिपशुपान् अपृच्छत् को वायम् जनक भवताम् उद्यमैति बभाषे नन्दस्त्वां सुदननु विधेयो मघवदो मघो वर्षे वर्षे सुगयति स वर्षे पृथिवीं नृणां वर्षायत्तम् निखिलम् उपजीव्यं महितले विशेषाद् अस्माकं तृणसलिलजीव्या हि पशवः इति श्रुत्वा वाजं पितुरै भवानाह सरसम् जिगेदन्नो सत्यम् मघवजनिदा वृष्टिरिदिय
अदृष्टं जीवानां सृजति खलु वृष्टिं समुचितां महारण्ये वृक्षाः किमिव बलम् इन्द्राय ददते इदं तावत् सत्यं यदिह पशवो न कुलधनं तदा जीव्यायासौ बलि आचलभद्रे समुचितः सुरेभ्योऽप्युत्कृष्टा ननु धरणि देवाक्षिदितले तदस्तेऽप्याराध्या इति जगदिदं त्वं निजजना भवद्वाजं श्रुत्वा बहुमतियुदास्तेऽपि पशुपा द्विजेन्द्रान् आर्चन्दो बलिमददुरुच्चै क्षितिभृते व्यदुप्रादक्षिण्यो सुवृषमनमन्नादरयुधाः त्वमादशैलात्मा बलिमखिलमाभिरपुरदः अवोचैवं तान् किमिह विददं मे निगदितं गिरीन्द्रो नन्वेष स्वबलि उपभुङ्क्ते स्ववपुषा अयं गोत्रो गोत्र विशिष कुपिते रक्षितुमलम् समस्तानित्युक्ता जगृषुरगिला गोकुलजुषः परिप्रीतायादाः खलु भव उपेदा व्रजजुषो व्रजं यावत्तावन् निजमगविभङ्गं निशमयन् भवन्तं जानन्नपि अधिगरजसा क्रान्तहृदयो न सेहे देवेन्द्रः वधुभरसिदात्मो न तिदपि मनुष्यत्वं यादो मधुभिदपि देवेष्वविनयम् विदत्ते चेन्नष्ट त्रिदश सदसा कोऽपि महिमा तदश्च त्वं शिष्ये पशुभगदकस्य श्रियमिति प्रवृत्तस्त्वं जेतुम् सकिलमगवा दुर्मदनिधिः त्वदावासं हन्तुम् प्रलयजलदानम्बरभुवि प्रहिन्वन् बिभ्राणः कुलिशमय अभ्रे पगमनः प्रदस्ते नैरन्त दहनमरुदाद्यैर्विकसितो भवन्मायानैव त्रिभुवनपदे मोहयदिकम् सुरेन्द्र क्रुद्धश्चेत् द्विजकरुणया शैलकृपयापि अनातङ्गोऽस्माकं नियत इति विश्वास्य पशुपान् अहो किं नायादो गिरिभिदिति सञ्चिन्त्य निवसन् मरुल्गेहाधीश प्रणुदमुरवैरिन् मम गदान् सर्वत्र गोविन्दनाम सङ्कीर्तनं गोविन्द गोविन्द दशकम् 63 गोवर्धनोद्धारणम् ददृशिरे किल तत्क्षणमक्षद स्तनितजुम्बित कम्बित दिक्कडाः सुषमया भव अङ्गतुलाङ्गदा प्रजपदोपरि वारिदरास्त्रया विपुलकरगमिश्रैः तोयदारानिपातैः दिशि दिशि पशुपानां मण्डले दण्ड्यमाने कुपितहरिकृदान्नः पाहि पाहीति तेषां वदनमधिधन्वन्
माबिबीत्यबाणीः कुलैः खलु गोत्रो दैवदं गोत्रशत्रोर्विहदि इह सरुन्द्या को नु वा संशयोऽस्मिन् इति सहसिदवादी देवगोवर्धनाद्रीं त्वरिद उदमुमूलो मूलदो बालदोर्भ्याम् तदनु गिरिवरस्य प्रोद्धृतस्यास्य तावत् सिकतिलमृदुदेशे दूरदो वारितापे परिकर परिमिश्रान् धेनुगोबानदस्ताद् उपनिदत् आददत्ता हस्तपद्मेन शैलम् भवति वृदशैले बालिकाभिर्वयस्यैः अपि विहितविलासम् केलिलापादितोले सविदमिलितधेनुर् एकहस्तेन कण्डू यदि सदि पशुबालाः तोषम् ऐषन् सर्वे अधिमहान् गिरिरेष तु वामगे करसरोरुहितं दरदे चिरा किमिदमल्बुदम् अद्रिबलम्निति त्वदवलोगिभिराकदि गोपगैः अहहदास्यममुष्य तोर्गिरीम् व्यदितबाहुरसावरोपये इति हरिस्त्वयि बद्धविगर्हणो दिवससप्तगम् उग्रमवर्षय अचलति त्वयि देवपताल्पदम् गलित सर्वजले च गणोत्करे अपहृदे मरुतां पदी त्वदभिसङ्गितदि समुभाद्रव सममुपेयुषि वर्षभरे तदा पशुपतेऽनुकूले च विनिर्गते विपो समुपाहितभूधरः प्रमुदितैः पशुपैः परिरेविषे धरणिमेव पुरा धृतवानसि क्षितिधरोद्धरणे तव श्रमः इति नुदस्कृतसै कमलापदे गुरुपुरालय पालय मां गदा सर्वत्र गोविन्दनाम सङ्कीर्तनं गोविन्द गोविन्द दशकम् 64 गोविन्द पट्टाभिषेकम् आलोक्य शैलो धरणादिरूपम् प्रभावमुच्चैः स्तव गोवलोकाः विश्वेश्वरम् त्वाम् अभिमत्य विश्वे नन्दम् भवज्जातरमन्वपृच्छन् गर्गोदितो निर्गदितो निजाय वर्गाय तादेन तव प्रभावः पूर्वादिगस्त्वै अनुरागयेषाम् ऐदिष्टताव बहुमानभारः तदोवमानो निदतत्वबोधः सुराधिराज सह दिव्यगव्या उदेत्य तुष्टा वसनष्टगर्वः स्पृष्ट्वा पदाब्जम् मणिमौलिनादे स्नेहस्नुदै स्वाम् सुरभिपयोभिः गोविन्दनामा गिरमभ्यमुञ्ज ऐरावतोपा दिव्यगङ्गा पादोऽभिन्द्रोऽपि जजादहर्षः सर्वत्र गोविन्दनाम सङ्कीर्तनं गोविन्द गोविन्द जगत्त्रयेशे त्वयि गोकुलेशे
तदाभिषिक्ते सदिगो भवाडघ नागेऽपि वैकुण्ठपदेऽप्यलभ्या श्रियं प्रपेदे भवदः प्रभावात् कदाचिदन्तर्यमुनं प्रभाते स्नायन् पिता वारुणपूरुषेण नीरस्तमानेदु महापुरीं त्वां वारुणीं कारणमत्यरूपः ससम्भ्रमं तेन जलाधिपेन प्रभूजितस्त्वं प्रतिगृह्यतादम् उपागतस्तक्षणम् आत्मगेहम् पिता वदत्तच्चरितं निजेभ्यः हरिं विनिश्चित्य भवन्तमेतान् भवल्पदालोकनबद्धतृष्णान् निरीच्य विष्णो परमं पदं दुरापमन्यैः त्वमदीदृशस्तान् पुरल्परानन्दरसप्रवाह प्रपूर्ण कैवल्य महापयोधौ चिरं निमग्ना खलु गोपसङ्गाः त्वयैव भूमन् पुनरुद्धृतास्ते करपदर्वदेवं देवकुत्रावतारे निजपदमनवाप्यं दर्शितं भक्तिभाजाम् तदिह पशुपरूपी त्वं हि साक्षात् परात्मन् पवनपुरनिवासिन् पाहि माम् आमयेभ्यः। सर्वत्र गोविन्दनाम सङ्कीर्तनं गोविन्द गोविन्द। दशकं 65 गोपिகளோடு பகவத் சமீப பிராப்தி. गोपीजनाय करिदं नियमावसाने मारोत्सवं त्वमद साधयितुं प्रवृत्तः सान्द्रेण चान्द्रमहसा शिशिरीकृताशे प्रापूर्यो मुरलिकां यज्ञाते सम्मूर्छनाद्भिरुदितस्वरमण्डलाभिः सम्मूर्छयन्तम् अखिलं भुवनान्तराळम् त्वद्वेणुनादम् उपगण्य विभोतरुण्यः तत्तादृशं कमपि चित्तविमोहमापुः तागेह कृत्य निरदा तनय प्रसक्ताः कान्तोपसेवन पराच्च सरोरुहाक्ष्यः सर्वं विसृज्य मुरलीरवमोहितास्ते कान्तारदेशम् अयि कान्ततनो समेताः काचिन्निजाङ्गपरिभूषणम् आददाना वेणुप्रणादम् उपकर्ण्य कृतार्थभूषाः त्वामाददाननु तदैव विभूषिताभ्यः तायेव संरुजिरे तव लोचनाय हारं निदम्ब भुवि काचन धारयन्ति काञ्चीं च कण्डभुवि देव समागता त्वाम् आरित्वम् आत्मजगनैस्य मुकुन्द तुभ्यं व्यक्तं बभाषैव मुग्धमुखी विशेषात् काचिल्कुजे पुनरसञ्जित कञ्जुलीका व्यामोहदः परवधूभिरलक्ष्यमाणा त्वामाययो निरुपम प्रणयादिभार राज्याभिषेक विजये कलशीधरेव काचिल्गृहा किल निरेतुम् अपारयन्त्यः त्वामेव देव हृदये सुदृढं विभाव्य देहं विधूय परचित्सुगरूपमेकम्
त्वामाविशन् परमिमा ननु धन्यधन्याः जारात्मना न परम् आत्मतया स्मरन्त्यो नार्यो गदा परमहं सगतिं क्षणेन तं त्वां प्रकाश परम् आत्मतनुं कथञ्चित् चित्ते वहन् अमृतमस्रा अश्नुवीय अभ्यागदाभिरभिदो व्रजसुन्दरीभिर्मुक्तस्मितार्धवदनः करुणावलोकी निःसीमकान्तिजलधिस्त्वमवेक्ष्यमाणो विश्वैकहृद्यः रमे परमेश भगवान् सर्वत्र गोविन्द नाम सङ्कीर्तनम् गोविन्द दशकम् 66 गोपीजन आह्लादनम् उपयादाना सुदृशा कुसुमायुध बाणपादविवशानाम् अभिवाञ्छितम् विदातुम् कृतमधिरपिता जगादवाममिव गगनगदं मुनिनिवहम् श्रावयितुम् जगिदकुलवधूधर्मम् धर्म्यम् खलु देवजनम् कर्मधुनो निर्मलस्य विश्वास्यम् आकर्ण्यते प्रदीपा वाणीम् एणीदृशः परम् दीनाः मामा करुणा सिन्धो परित्यजेदि अधिजिरम् विलेपुस्ता तासाम् रुधिरैलभिदैः करुणाकुलमानसो मुरारे त्वम् ताभिः समम् प्रवृत्तो यमुना पुलिनेषु काममभिरन्तुम् चन्द्रकरस्यन्दलस सुन्दर यमुना तडान्तवीदिषु गोपीजनोत्तरीयैर् आबादित संस्तरो निशीदस्त्वम् सुमधुर नर्मालवनैः करसङ्ग्रहणैः च चुम्बनोल्लासैः अडालिङ्गनसङ्गैः त्वमङ्गनालोक आकुली च कृशे वासोहरणदिने यद्वासोहरणम् प्रतिश्रुतम् तासा तदभिविभोरसविवश स्वान्दानाम् कान्तसुध्रुवाम् अददः कन्दलितकर्मलेशम् कुन्दमृदुस्मेरवक्त्रपादोजम् नन्दसुदत्वाम् त्रिजगद् सुन्दरम् उपगुह्य नन्दिताः बाला विरहेष्वङ्गारमयः शृङ्गारमयश्च सङ्गमे हि त्वम् निधराम् अङ्गारमयस्तत्र पुनः सङ्गमे विचित्रमिदम् राधा तुङ्गपयोदर साधुपरीरम्बलोलुपात्मानम् आराधये भवन्तम् पवनपुराधीश समय सकलगता सर्वत्र गोविन्द नाम सङ्कीर्तनम् गोविन्द गोविन्द दशकम् 67 गोपी गर्भ प्रशमनम् वृत्तम् उपेन्द्रवज्रा स्फुरत्परानन्दरसात्मकेन त्वया समासादितभोगलीलाः असीमम् आनन्दभरम् प्रपन्ना महान्तमापो मदमम्बुजाक्ष्यः निलीयते सौ मयिमय्यमायम् रमापतिर्विश्वमनोभिरामः इति स्म सर्वा कलितापि माना
निरीच्य गोविन्द तिरोहितो भूः वृत्तम् उपजाति राधाविदां तावद् अजातगर्भाम् अधिप्रियां गोपवधूं मुरारें भवानुपादाय गतो विदूरं तया सह स्वैरविहारकारीं वृत्तम् उपेन्द्रवृत्रा तिरोहिते दत्त्वयि जाततापाः समं समेता कमलाय दाक्ष्यः वने वने त्वां परिमार्गयन्त्यो विषादमाभू भगवन्नपारम् वृत्तम् उपेन्द्रवृत्रा हा चूद हा चम्बक कर्णिकार हा मल्लिके मालति बालवल्यः किं वीक्षितो नो हृदयैकचोर इत्यादिदास्त्व प्रवणा विलेपुः वृत्तम् उपजाति निरीक्षितोऽयं सखि पङ्कजाक्षः पुरो ममत्या कुलमालपन्दी त्वां भावना चक्षुषि वीक्षकाजी तापं सगीना द्विगिणी चकार वृत्तम् उपेन्द्रवज्रा त्वदात्मिकास्ता यमुना तडान्ते तवानुचप्रु किल चेष्टितानि विजित्य भूयोऽपि तदैव मानाद् त्वया विमुक्ता दशुसुष्टराधाम् वृत्तम् उपेन्द्रवज्रा ततः समन्ता विपिने समन्दाद् तमोऽवतारा वदिमार्गयन्त्यः पुनर्विमिश्रा यमुना तडान्ते वृषं विलेभुश्च जगुर्गुणांस्ते वृत्तम् उपजाति तदा व्यथा सङ्कुलमानसानां व्रजाङ्गनानां करुणैकसिन्धो जगत्त्रयी मोहनात्मा त्वं प्रादुरासीर् अयि मन्दहासी वृत्तम् इन्द्रवज्रा सन्दिग्ध सन्दर्शनमात्मकान्तम् त्वां वीक्ष्य तन्य सरसा ददानीम् किं न चक्रु प्रमदादिभाराद् सत्त्वं ददात् पालय मारुदेश सर्वत्र गोविन्दनाम सङ्कीर्तनं गोविन्द गोविन्द दशकम् 68 गोपिகளோடு परमाह्लादं वृत्तं सम्मद तव विलोकना कृष्ण गोपिका जनाः प्रमद सङ्गुला कृष्ण पङ्कजेक्षणा अमृतधारया कृष्ण संप्लुता इव स्निदिददां ददु कृष्ण त्वत्पुरोगता तदनु काचन कृष्ण त्वत्कराम्बुजम् सपदि सिग्नदी कृष्ण निर्विसङ्गिता गणपयोदरे कृष्ण सन्निधाय सा पुलग संवृता कृष्ण कस्तुषीचिरम् तव विभो परा कृष्ण कोमलम्बुजम् निजगलान्दरे कृष्ण पर्यवेष्टय कलसमुद्गतम् कृष्ण प्राणमारुतम् प्रतिनिरुन्धरी कृष्ण वादिहर्षुला अभगदत्रपा कृष्ण काभिकामिनी तव मुगाम्बुजा कृष्ण पूकचर्विदम् प्रतिगृह्यत कृष्ण वक्त्रपङ्कजे निददति गदा कृष्ण पूर्णकामता जिगरुणो वने कृष्ण संविहाय माम् अभगदोऽसिता कृष्ण त्वामिह स्पृशे इति सरोषया कृष्ण तावदेगया सजललोचनं कृष्णमीचिरो भवान् इति मुदा कुलैः कृष्ण वल्लवीजनैः सममुभागदो कृष्ण यामुने तडे मृदुभुज भरैः कृष्ण कल्पिदासने भूसृणबासुरे कृष्ण पर्यशोभता गदिविदा कृपा कृष्ण केभि सर्वदो
हृदयोदया कृष्णा केजिदाश्रिते करिचिदीदृशा कृष्णा मादृशेष्वभीति अभिहितो भवान् कृष्णा वल्लवी जनैः अयि कुमारिका कृष्णा दैवसङ्गदा कठिनदा मयि राधे प्रेम कादरे मयि तु चेदसो राधे वोऽनुवृत्तये कृतमिदं मये राधे योषिवान् भवान् अयि निशम्यदा राधे जीववल्लभाः प्रियतमो जनो राधे नेतृशो मम तदिगरम्यदा राधे रम्ययामिनीषु अनुपरोदमीत्यदेयालपो विभो इति गिरादितं कृष्ण मोदमेदुरै व्रजवधूजनैः कृष्ण साकमारमन् कलितकौतुको कृष्ण दासकेलने गुरुपुरीपदे गदा गुरुपुरीपदे कृष्ण पाहि मां गदा गुरुपुरीपदे कृष्ण पाहि मां गदा दशकं 69 रासक्रीडै वृत्तं कुसुममञ्जरी केशपाशधृतपिञ्जिका इदधि सञ्जलन्मकरकुण्डलम् हारजालवनमालिका ललितम् अङ्गरागगनसौरभम् पीतचेलधृतकाञ्जि काञ्जिद उदञ्जदं सुमणिनूपुरम् दासकेलिपरिभूषितं तव हि रूपमीश कलयामहे तावदेव कृतमण्डने कलित कञ्जुलीककुचमण्डले गण्डलोलमणिकुण्डले युवति मण्डले तपरिमण्डले अन्दरासगल सुन्दरी युगल विन्दिरारमण सञ्जरन् मञ्जुळाम्बरनुरासकेलिमयि कञ्जनाभसमुपादद वासुदेव तव वासमानमिह रासकेलिरसौरभम् दूरदोऽपि खलु नारदाददिद आकलय्य कुतुकाकुल वेशभूषणविलास पेशलविलासिनी सदसमावृता नागतो युगपदागता वियदि वेकतो दसुरमण्डली वेणुनादकृततानदान गानरागगनि योजना लोभनीय मृदुपादपादकृत तालमेलन मनोहरम् पाणिसङ्क्वणित कङ्कणं च मुहुः अंसलङ्घितपराम्बुजम् श्रोणिबिम्बजलदम्बरं भजदरासकेलिरसडम्बरम् श्रद्धया विरसि तानुगानकृत तारतार मधुरस्वरे नर्तने ललिताङ्गहार लुलिताङ्गहार मणिभूषणे सम्मदेन कृत पुष्पवर्षमलमुन्मिष दिविशताङ्गुलम् चिन्मये द्वैनिलीयमान इव सम्मुमोद सवधूकुलम् स्विन्नसन्नतनुवल्लरी तदनु काविनाम पशुपाङ्गना कान्दमं समवलम्बरे स्मदव कान्तिपारमुकुलेक्षणा
काचिताचलित कुन्दला नवपटीरसारखन सौरभम् वञ्जनेन तव सञ्जुचुम्बभुजम् अञ्जितोरुपुलकाङ्गुरा काभिकण्डभुवि सन्निधाय निजगण्डमाकुलितकुण्डलम् पुण्यपूरनिधिरन्ववाप तव पूगचरिदरसामृतम् इन्दिराविहृदि मन्दिरम् भुवनसुन्दरम् हि नडनान्दरे त्वामवाप्य ददुरङ्गना किमु न सम्मदोन्मददशान्तरम् गानमीश विरतं क्रमेण किल वाद्यमेलनमुपारतम् ब्रह्म सम्मदरसाकुला सदसि केवलम् अनुदुरङ्गना नाविरन्न विजनीपिका किमपि कुन्दलीम् अपि च कञ्जुलीम् ज्योतिषाम् अभिकदम्बगम् दिवि विलम्बितम् किमपरम् ब्रुवे मोदश्रीं विभुवनं विलाप्य विकृतिं समाप्य च ततो विभो केलिसंहृदित निर्मलाङ्गनव घर्मलेश सुभगात्मना मन्मता सदन चेतसां पशुप योषितां सुहृदचोदितः तावदा कलित मूर्तिराददित मारवीर परमोत्सवान् केलिवेद परिलोलिता विरविलालिता विरबलालिभिः स्वैरमीशननु सूरजा पयसि चारुनाम विहृतिं व्यदा काननेऽपि च विसारि शीतल किशोर मारुद मनोहरे शूनसौरभमये विलेसिर विलासिनी शद विमोहनम् कामिनी हृदिः यामिनीषु खलु वामनीय कनिधे भवान् पूर्णसम्मदरसार्णवम् कमपि योगिगम्यम् अनुभावयन् ब्रह्मशङ्करमुखानपीह पशुपाङ्गनासु बहुमानयन् भक्तलोक गमनीय रूप कमनीय कृष्ण परिपाहि माम् भक्तलोक गमनीय रूप कमनीय कृष्ण परिपाहि माम् भक्तलोक गमनीय रूप कमनीय कृष्ण परिपाहि माम्। सर्वत्र गोविन्द नाम संकीर्तनं गोविन्दा गोविन्द। इति त्वयिरसाकुलं रमितवल्लभे वल्लभा कदापि पुरमम्बिका कमिदुरम्बिका कानने समेत्य भवता समम् निशि निषेव्य दिव्योत्सवम् शुभम् सुशूरप्रसीत् प्रजवमुग्रनागस्तदा समुन्मुखमधोमुखैर् अभिहतेऽपि तस्मिन् बलात् अमुञ्चति भवत्पदे न्यपति पाहि पाहीति तैः तदा खलु पदा भवान् समुपगम्य तस्पर्शदम् भवौ सचलिताम् तनुम् समुपसाद्य वैद्याचरीम् सुदर्शनधर प्रभो ननु सुदर्शनाख्योऽस्म्यहम् मुनिक्वचितवाहसम् कैरमाम्य दुर्वाहसम्
भवत्पद समर्पणात् अमलतां गतोऽस्मि यसौ सुवर्णिजपदं ययौ रजपदं च गोपामुदा कदापि खलु सीरिना विहरति त्वयि स्त्रीजनैः जहारगणदानुग सकिल सङ्गशूरो बला अधिद्रुतमनुद्रुत समदमुक्त नारीजनम् रुरोहित शिरोमणि अलकृते सदस्या तदा दिनेषु सहृदृजनैः सह वनेषु लीलापरम् मनोभव मनोहरम् रसितवेणुनादामृतम् भवन्तमभरीदृशाम् अमृतपालनादायिनम् विचिन्त्य किमुनालवन् विरहतापिता गोपिका भोजराजमृदकस्त्वदकश्चित् कष्टदुष्टपददृष्टिरविष्टः निष्ठुराकृतिरपष्टुनिनाद तिष्ठते भवते वृषरूपी साक्वरोध जगति हृदिहारी मूर्तिमेष बृहतीम् प्रददानः भक्तिमासु परिपूर्य पशूनाम् छन्दसामितिमवाभवन्तम् तुङ्गशृङ्गमुगमाश्वभियन्तम् सङ्गृह्य रभसादभियन्तम् भद्ररूपमभिदैत्यमभद्रम् मर्दयन्न मदयः सुरलोकम् चित्रमद्य भगवन् वृषगाता सुस्थिराजनि वृषस्थितिरुभ्याम् वर्तते स वृषचेतसि भूयाम् मोदयित्यभिनुतोऽसि सुरैस्त्वम् औषधानि परिधावद दूरम् वीक्ष्यतामयमिहोक्षमिपेति इत्थमातः सिदैः सह गोपैः गेकरस्त्वमववाद पुरेश सर्वत्र गोविन्दनाम सङ्कीर्तनम् गोविन्दा ദശകം 71 കേശിവധവും വ്യോമാസുരവധവും വൃത്തം ഇന്ദ്രവജ്ര യത്നേഷു സർവേഷോഭിനാവകേശി കേശി സഭോജേ ശിരുരിഷ്ടബന്ധുഃ ത്വാം സിന്ധുജാവാപ്യ ഇതീവ മത്വാ സംപ്രാപ്തവാൻ സിന്ധുരവാജിരൂപഃ വൃത്തം ഉപജാതി गन्धर्वतां येष गदोभिरुक्षैः नादैः समुद्वेजितसर्वलोकः भवद्विलोकावधिगोपवाडीं प्रमथ्य पाप पुनराबदत्वाम् ताच्चात्पिदाङ्ग्रे स्तवताच्य एष शिक्षेपवक्षो भुविनामपादम् गोपदागात कदा निशम्य स्वेनाभिशक्यम् तदिदीव मोहात् प्रभञ्जयन्नस्य गुराञ्जलन्ताग अमुञ्ज चिक्षे विददूरदूरम् सम्मूर्छितोऽपि यदि मूर्छितेन क्रोधोष्मणा खादितुमाधृतस्त्वाम् वृत्तम् उपेन्द्रवज्र त्वं वाहदण्डे हृदधी च वाहा दण्डं न्यदास्तस्य मुखे ददानीम् तद्वृद्धिरुद्ध श्वसनो गदासुः सप्ती भवन्नप्ययमैक्यमागाद वृत्तम् उपजाति आलम्बमात्रेण पशोऽसुराणा प्रसादगे नूत्नैवाश्वमेधे हृदे त्वया हर्षवशासुरेन्द्राः त्वां तुष्टुः केशवनामधेयम् वृत्तम् इन्द्रवज्र कंसाय देशौरिसुधत्वमुक्त्वा तं तत्त्वदोत्कम् प्रतिरुध्य वाजा प्राप्तेन केशि क्षपणावसाने
श्रीनारदेन त्वमभिष्टुतो भूः वृत्तम् उपजाति कदा विगोपै सह गाननान्ते निलायन क्रीडनलोलुपम् त्वाम् मयात्मज प्राप दुरन्तमायो व्योमाभिदो व्योमचरोवरोधी सचोरपालायिदवल्लवेषु चोरायितो गोपशिशून् पशून् च सुकृत्वा पिददेशिलाभिः त्वया च बुद्ध्वा परिमत्तितो भूत् एवं विदैश्चाद्भुतकेलिभेदै आनन्दमूर्च्छा अदुलाम् व्रजस्य पदे पदे नूतनयन्न सीमा परात्मरूपिन् पवनेशपायाः सर्वत्र गोविन्दनाम सङ्कीर्तनम् गोविन्द गोविन्द दशकम् 72 अक्रूरागमनम् वृत्तम् वसन्ततिलक कंसोदनारदगिरा व्रजवासिनम् त्वाम् आगण्यदीर्णहृदय सहि गान्धिनेयम् आहूय कार्मुकमगच्छलदो भवन्तम् आनेतुमेन महिनो अहिनादशायिन् अक्रूर एष भवतम् नृपरश्चिराय त्वद्दर्शनाक्षममना क्षितिपालभीत्या तस्यैव पुनरीचितुमुद्यतस्त्वाम् आनन्दभार अविभूरितरम् बभार सोऽयम् व्रतेन सुहृदी भवतो निवासम् गच्छन् मनोरथगणाम् त्वयि धार्यमाणाम् आस्वादयन् मुहुरपाय भयेन दैवम् सम्प्रार्थयन् कवि न किञ्चिदभिव्यजानात् रक्ष्यामि वेदशतगीतगतिम् पुमांसम् स्प्रक्ष्यामि किंचिदपि नाम परिष्वजेयम् किं वक्ष्यते स खलु माम् पुनुवीक्षितः स्यात् इत्थम् निनाय स भवन्मयमेव मार्गम् भूयक्रमात् अभिविशन् भवदङ्घ्रिपूतम् वृन्दावनम् हरविरिञ्ज सुराभिवन्द्यम् आनन्दमग्न इव लग्न इव प्रमोहे किं चन्द्रशान्दर अवापन पङ्कजाक्ष नवन्दद भवद्विहृदिस्थलानि वांसुष्वपेष्टद भवत्सरणाङ्गिदेषु किं ब्रूमहे बहुजनो अभिजाता एवं तु भक्तितरला विरला परात्मन् स्वायं स गोपभवनानि भवच्चरित्र गीतामृतप्रसिद्ध कर्णरसायनानि पश्यन् प्रमोदसरिते किलोह्यमानो गच्छन् भवद्भवनसन्निधिदन्मयासीत् तावद्ददर्श पशुदोकविलोकलोलम् भक्तोत्तमा गतिमिव प्रतिपालयन्तम् भूमन् भवन्दमयमग्रजवन्दमन्द ब्रह्मानुभूतिरससिन्धुविवोद्वमन्दम् सायन्दना प्लव विशेष विविक्तगात्रौ गौपीदनीलरुचिराम्बरलोभनीयौ प्रपञ्चधृतभूषण चारुवेषौ मन्दस्मितार्धवदनौ सयुवान्ददर्श सर्वत्र गोविन्दनाम सङ्कीर्तनम् गोविन्द गोविन्द दूराग्रदा समवरुह्य न मन्दमेनम् उत्थाप्य भक्तकुलमौलिमतोपगूहन् हर्षान्विताक्षरगिरा कुशलानुयोगी पाणिम् प्रगृह्य सबलो दधृतान्विनेत नन्देन साकममितादरमर्चयित्वा
तं यादवं तदुदितां निशमय्यवार्ताम् गोपेषु भूपति निषेधकथान् निवेद्य नानाकथाभिरिदस्तेन निशयमनैषीः चन्द्रागृहे किमुद चन्द्रभगागृहेनु राधागृहेनु भवने किमु मैत्रविन्दे दूतो विलम्बद इति प्रमदाभिरुच्चै आशङ्कितो निशिमरुत्पुरनादपायाः सर्वत्र गोविन्दनाम सङ्कीर्तनम् गोविन्द गोविन्द दशकम् 73 भगवान् मधुरापुरी यात्रा वृत्तं वसन्तमालिका निशमय्यतवादयानवार्ता वृषमार्तां पशुपालपालिकास्ताम् किमिदं कथं निद्वीमा समवेदा परिदेविदान्यकुर्वन् करुणानिधिरेश नन्दसूनुः कथमस्मान् विसृजे अनन्यनादाः वदनः किमु दैवमेवमासीत् इति तास्वद्गतमानसा विलेपुः चरमप्रहरे प्रतिष्ठमानः सह निजमित्रमण्डलैश्च परितापवरं निदम्बिनीना समयिष्यन् व्यमुजः सकायमेकम् अचिरादुभयामि सन्निधिं वो भविता साधुमयैव सङ्गमश्रीः अमृताम्बुनिधौ निमज्जयिष्ये हृदमित्याश्वसिता बतूरकार्षीः स विषादभरं सयाञ्जमुच्चैः अधिदूरं वनिताभिरीच्यमाणः मृदु तद्दिशि पादयन्नपाङ्गान् सबलो अक्रूररथेन निर्गतो भूः मनसा बहुलेन वल्लभानां मनसा चानुगतोदवल्लभानाम् तमिदं विषण्णवृक्षम् समतीतो यमुना तडीमयासीः नियमाय निमज्य वारिणि त्वाम् अभिवीच्यादरदेवि गान्धिनेयः दिवसो जनि किं नितं दिपोस्ते ननु चित्रं त्ववलोकनं समन्दात् पुनरेष निमज्य पुण्यशाली पुरुषं त्वां परमं भुजङ्गभोगे हरिकम्बुगदाम्बुजैः स्फुरन्तम् सुरसिद्धौ गपरीतमालुलोके सतता परमात्मसौख्यसिन्धौ विनिमग्नः प्रणुवन् प्रकारभेदैः अविलोक्य पुनश्च हर्षसिन्धो अनुवृद्ध्या पुलका हृदययो त्वाम् किमु शीतलिमा महाञ्जलेय पुलगोऽसाविधि चोदितेन तेन अधिहर्ष निरुद्धरेण सार्धम् रथवासी पवनेश पाहि मां त्वम् सर्वत्र गोविन्दनाम सङ्कीर्तनम् गोविन्द गोविन्द दशकम् 74 भगवानोडु मधुरापुरी प्रवेशम् सम्प्राप्तो मधुरा दिनार्धविगमे तत्रान्तरस्मिन् वसन् आरामे विहिदासन सखिजनैर्यादपुरी वीक्षितुम् प्रावो राजपदं शिरश्रुति धृत व्यालोक कौतूहल श्रीपुंसोद्यत गण्य पुण्यनिगलैर् आकृष्यमाणोऽनु किम् त्वल्पादद्युतिवत्सराग सुभगा त्वन्मूर्तिवद्योषितः सम्प्राप्ता विलसत्पयोदररुजो
लोला भवदृष्टिः हारिण्यस्त्वदुरस्तलीव दयिते मन्दस्मितः प्रौढिवन् नैर्मल्योलसिता कचौ करुजिव राजा कलापाश्रिता तासाम् आकलयन्न पाङ्गलवनैः मोदम् प्रहर्षाल्बुध व्यालोलेषु जनेषु तत्र रजगम् कञ्जिल्पडीम् प्रार्थयन् दास्यति राजकीयवसनम् याहीदितेनोदितः सद्यस्तस्य करेण शीर्षमहृदा सोऽप्याभपुण्याङ्गदीम् भूयो वायकमेकमायतमतीम् दोषेण वेषोचितम् दाश्वांसं स्वपदम् निनेद सुकृतम् को वेद जीवात्मना मालाभिस्तवगैस्तवे अभिपुनर्मालाकृता मानितो भक्तिम् तेन वृदा विदेशितपरा लक्ष्मीं च लक्ष्मीपदे कुब्जाम् अब्जविलोचनाम् पदि पुनः दृष्ट्वाङ्गरागे तया दत्ते साधु किलाङ्गरागमददाः तस्या महान्तं प्रीति चित्तस्तामृतसाम् अदप्रदीर्तुम् पात्रेऽपि तस्या स्फुटम् गृह्णन्मञ्जुकरेण तामुदनय तवर्जगत्सुन्दरी तावन्निश्चितवैभवास्तव विभो नात्यन्तपावाजना यत्किञ्चिल् ददते स्म सत्यनुगुणम् ताम्बूलमाल्यादिकम् गृह्णानः कुसुमादि किञ्चन तदा मार्गे निबद्धाञ्जलि नादिष्टम्बदः यदोत्य विपुलाम् आर्तिम् व्रजामि प्रभो एष्यामीति विमुक्तयापि भगवन् आलेपदात्र्यातया दूराल्कादरया निरीशितगदी सम्प्राविशो गोपुरम् आघोषानुमिदत्वदागममः हर्षोललल्देवगी वक्षोजप्रगळल्पयोरसमिषात् त्वल्कीर्तिरन्तर्गता आविष्टो नगरी महोत्सववतीम् कोदण्डशालाम् व्रजन् माधुर्येण नु तेजसानुपुरुषै दूरेण दत्तान्तरः स्रग्भिर्भूषितम् अर्चितम् वरदनु मामेदि वादाल्पुरः प्रागृह्णा समरोपय किल समा काक्षीरबाक्षीरपि श्वकं सक्षबणोत्सवस्य पुरतः प्रारम्भतुर्योपमः छाबध्वंसमहाध्वनिस्तव विभो देवानरोमाञ्जय कंसस्यापि च वेबदुस्तदुदित कोदण्डकण्डद्वयी चण्डाप्याहदरक्षिपूरुषरवै बुल्गुलितो भूत्वया शिष्टै दुष्टजनैश्च दृष्टमहिमा प्रीत्या च भीत्या ततः सम्पश्यन् पुरसम्पदम् प्रविचरन् सायं गदो माटिका श्रीदाम्ना सह राधिका विरगजम् खेदम् वदन् प्रस्वपन् आनन्दन् अवतार कार्यगणनाद्
आदेश संरक्ष माम्। सर्वत्र गोविन्दनाम सङ्कीर्तनम् गोविन्द गोविन्द। दशकम् 75 कंसवदम्। प्रातः सन्द्रस्तभोजक्षिरिपदिवजसा प्रस्तुते मल्लतुर्ये सङ्गे राज्ञाम् च मञ्जान् अभिययुषिपदे नन्दगोपे विहर्म्यौ कंसे सौदादिरूढे त्वमपि सह बल सानुगच्चारुवेषो रङ्गद्वारम् गतो भूः कुपित कुवलया पीडनागा बलीडम् पापिष्टा वेहि मार्गान् द्रुतविधिवजसा निष्ठुर क्रुद्धबुद्धे अम्बष्टस्य प्रणोदाद् अधिगजवजुषा अस्तिना गृह्यमाणः केलीमुक्तोदगोपी कुजकलशदिनम् कुम्भमस्य व्याहत्यालीयधास्त्वम् शरणभुवि पुनः निर्गतो वल्गुगासी अस्तप्राप्योऽप्यगम्यो जडिति मुनिजनस्येव धावन् गजेन्द्रम् नापात्य भूमौ पुनरभिपततः तस्य दन्तम् सजीवम् मूलाद् उन्मूल्य तन्मूलकमहितमः मौक्तिकान्यात्ममित्रे प्रादास्त्वम् हारमेऽपि ललितविरजितम् राधिकायै दिशेदि गृह्णानन्दन्दमंसे युधमदहलिना रङ्गमङ्गाविशन्दम् त्वामङ्गल्याङ्गभङ्गीर् अभसहृदमनो लोचना विचलोकाः अम्भो धन्यो हि नन्दो नहि पशुबालाङ्गना नो यशोदा नो धन्येक्षणा स्म जगदि वयमे वेदि सर्वे शशंसुः पूर्णं ब्रह्मैव साक्षात् निरवधि परम् आनन्द सान्द्र प्रकाशम् गोवेषु त्वम् विलासी न खलु बहुजनैः तावदा वेदितो भूः दृष्ट्वा दत्त्वाम् तदेदम् प्रथमम् उपगते पुण्यकाले जनौगाः पूर्णानन्दाविभावा सरसमभिजगो स्वल्कृतानि स्मृतानि चाणूरो मल्लवीर तदनु नृपगिरा मुष्टिको मुष्टिशाली चाभिभेदे जडजडिदिमिदो मुष्टिपादादिरूक्षम् उल्पादाबादनाकर्षण विवितरणान् आसदाम् तत्र चित्रम् मृत्यो प्रागेव मल्ल प्रबुदगमदयम् भूरिशो बन्धमोक्षान् आदिकष्टम् कुमारौ सुललितवपुषौ मल्लवीरौ कठोरौ न द्रक्ष्यामो वजाम त्वरितमिति जने भाषमाणे तदानीम् चाणूरम् तम् करोल्ब्राह्मण विगलदसुम् पोदयाम् आसितोर्व्याम् पिष्टोन्मुष्टिकोऽपि धृतमदहलिना नष्टशिष्टै ददावे कंसः संवार्य तूर्यम् गलमरिरविदन् कार्यमार्यान् पितृंस्तान् आहन्तुम् व्याप्तमूर्तेः
तव च समशिष दूर उत्सारणाय दृष्टो दुष्टोक्तिभिस्त्वं गरुडैव गिरिं मञ्जन्नुदञ्च गर्गव्यावल्गदुःसंग्रहमभिजहडात् प्राग्रही औग्रसेनी सद्यो निष्पिष्टसन्ध्यो भुवि नरपदिमापात्य तस्योपरिष्टा त्वय्यापात्ये तदैव त्वदुपरिपतिता नागिना पुष्पवृष्टिः किं ब्रूमस्तदानीं सततमभिभिया त्वल्कदान्वासभेजे सायुज्यं त्वद्वदोत्था परमपरमियं वासना पालने मे तल्भ्रातृ नष्टपिष्ट्वा द्रुतमदपितरो सन्नमन्नुग्रसेनम् कृत्वा राजानमुच्चै यदुकुलमखिलम् मोदयन् कामदानै उत्तमं चोद्धवमरपुरोराप्तनीतिं सगायम् लब्ध्वा तुष्टो नगर्याम् भवनपुरपदे रुन्धि मे सर्वरोगा सर्वत्र गोविन्दनाम सङ्कीर्तनम् गोविन्द गोविन्द।